इति ऐक्षिणम् अपश्यत्। बहुभिः बहुदोल्लेखात् एकस्योल्लेखितामता एकस्यैव वस्तुनः अनेकैः जनैः बहुप्रकारेण वर्णनं क्रियते चेत् उल्लेखालङ्कारः। तस्य लक्षणं किं? बहुभिर्बहुदोल्लेखात् एकस्योल्लेखिता मता इति। तस्य उदाहरणं स्त्रीभिः कामः प्रियैश्चन्द्रः कालः शत्रुभिरैक्षितः। यत्र एकस्यैव वस्तुनः बहुभिः बहुधा कल्पनं भवति तत्र उल्लेखालङ्कारः। सः नाम कश्चन नायकः स्त्रीभिः किं चिन्तयन्ति? कामः इति, प्रियैः चन्द्रः इति, शत्रुभिः कालः इति पश्यन्ति। तथा दृश्यते तत्रस्थ नायकः, तदेव उल्लेखालङ्कारः। वस्तुतः उदाहरणे वर्णनीयः कश्चन राजा एकः एव अस्ति, एकः एव पुरुषः। स तु कथं दृश्यते? बहुभिः जनैः भिन्न भिन्न रूपेण दृष्टः। यथा स्त्रीभिः सः कामः इति, प्रियैः चन्द्रः इति, तथा शत्रुभिः कालरूपेण दृष्टः। एकस्यैव राज्ञः बहुभिः भिन्नरूपेण वर्णनात् अत्र उल्लेखालङ्कारः इति स्पष्टतया अवगच्छति। अवगतं न वा? आम् माता। ओके, कोऽपि संशयः अस्ति वा? न माता। अस्तु। तदनन्तरम् उत्प्रेक्षा। उत्प्रेक्षा नाम संभावना, संभावना इत्यर्थः। नाम ऊहितुं यत्र अवकाशः भवति तत्र उत्प्रेक्षा। अयमपि अलङ्कारः सादृश्यमूलकः, नाम उपमान उपमेयोः मध्ये विद्यमानं सादृश्यमत्र उत्प्रेक्ष्यते, संभाव्यते इत्यर्थः। निषेधं विना यत्र कारणे फले स्वरूपे वा अतिशय संशयः क्रियते तत्र उत्प्रेक्षा भवति। अत्र संशयः नाम उत्कटकोटिक संशय विषयी क्रियते चेत् संशयः, अर्थात् प्रकृतस्य उपमेयस्य समेन नाम उपमानेन संभावना क्रियते चेत् तत्र उत्प्रेक्षालङ्कारः। उत्प्रेक्षा उन्नीयते यत्र हेत्वादिनिःसृतिं विना तन्मुख श्रीकृतेनूनं पद्मैः वैरायते शशि इति तस्य चन्द्रपद्मयोः विरोधः स्वाभाविकः। न मुखकान्ति लिप्सा हेतुकः, नाम लब्धुम् इच्छा लिप्सा इत्यर्थः। तथापि तत् हेतुकत्वेन संभावना तु उत्प्रेक्षालङ्कारः। उत्प्रेक्षा व्यज्यते शब्दैरिव। स्पष्टतया न भवति। उत्प्रेक्षा
ऊहितुं शक्यते। एवम् उत्प्रेक्षालङ्कारः। हरि ओम्। माता अस्ति वा? हरि ओम् श्रूयते? न श्रूयते माता। श्रूयते माता। इदानीं श्रूयते। विरामं सम्भवति। हरि ओम्। माता इदानीं श्रूयते। अलङ्कारः न श्रुत ध्वनिः डिस्टर्बेन्स्। अखिला माता माता न श्रूयते किम्? न श्रूयते माता। किं कारणम्? इदानीमपि न। इदानीं श्रूयते। इदानीं श्रूयते माता। इदानीमपि न श्रूयते? इदानीं श्रूयते माता। इदानीं श्रूयते। कापि समस्या स्यात् अद्य? प्रातः आरभ्य एवमेव अस्ति मम गृहे काचित् समस्या। अस्तु। उत्प्रेक्षा। उत्प्रेक्षा नाम संभावना इत्यर्थः। अयमपि अलङ्कारः सादृश्यमूलकः। उपमान उपमेयोः मध्ये विद्यमानं सादृश्यं यत्र भवति तत्र उत्प्रेक्षालङ्कारः इति। उपमान उपमेयोः मध्ये विद्यमानं सादृश्यमेव उत्प्रेक्षा। उत्प्रेक्षा उन्नीयते यत्र हेत्वादिर्निह्नुतिं विना। त्वन्मुख श्रीकृतेनूनं पद्मैर्वैरायते शशि इति तस्य लक्षणं, तस्य उदाहरणं। नाम चन्द्रपद्मयोः विरोधः स्वाभाविकः भवति। न मुखकान्तिलिप्सा हेतुकः, तथापि तत्तु हेतुकत्वेन संभावना तु उत्प्रेक्षालङ्कारः भवति। यत्र
सम्भावितुम् ऊहितुम् अवकाशः भवति तत्र उत्प्रेक्षालङ्कारः। स्पष्टं वा? तदनन्तरं परिणामः। नाम परिणामालङ्कारे उपमानम् उपमेयं च अभिन्नं संसूच्य उपमेयेन उपमानस्य उपयोगं क्रियते चेत् तत्र परिणामालङ्कारः। उपमेयेन उपमानस्य उपयोगं क्रियते। अलङ्कारेऽस्मिन् उपमेयद्वारा उपमानं परिणाम्य अन्वयं प्राप्नोति। तदर्थमेव परिणामः इति अस्य अलङ्कारस्य नामापि। एतत् अस्य अलङ्कारस्य लक्षणं परिणामः अनयोः यस्मिन् अभेदः पर्यवस्यति। कान्तेन पृष्टा रहसि मौनमेवोत्तरं ददौ। कान्तेन रहसि पृष्टा मौनेन उत्तरं ददौ। यस्मिन् अनयोः नाम उपमान उपमेययोः अभेदः पर्यवस्यति तत्र परिणामालङ्कारः। रहसि कान्तेन पृष्टा उत्तरं मौनमेव ददौ। नाम उदाहरणे उत्तरम् उपमेयः भवति। उपमेयेन उपमानस्य उपयोगं यत्र क्रियते तत्र परिणामः। अत्र उत्तरे मौनस्य आरोपः कृतः। मौनं वस्तु शब्दप्रतिपाद्य न भवितुमर्हति। तेन दानक्रियया सह तस्य अन्वयः न सम्भवति। तदर्थम् उत्तरपदेन सह तस्य मौनस्य अभेदभावं कृत्वा दानक्रियायां सम्बन्धः कर्तुं शक्यते। अस्मात् अत्र परिणामालङ्कारः नाम अभेदः यत्र भवति उपमान उपमेययोः तत्र परिणामालङ्कारः। कान्ता रहसि पृष्टे सति उत्तरमपि मौनेन एव भवति। मौनं वस्तु शब्दप्रतिपाद्य न भवितुमर्हति। तस्मात् किं कर्तुं शक्यते? दानक्रियया सह तस्य अन्वयः न सम्भवति। तदर्थं किं कृतम्? उत्तरपदेन सह नाम तस्य मौनस्य अभेदभावं कृत्वा दानक्रियायां सम्बन्धः कृतः। तस्मात् परिणाम अलङ्कारः। स्पष्टम्? हरि ओम्। आं माता। कोऽपि संशयः अस्ति वा? आं माता। स्पष्टम्। अग्रे गन्तुं शक्यते? आं माता, अग्रे गन्तुं शक्यते। किं? परिकरः। परिणामः तदनन्तरं परिकरः। परिकरः केनापि विशेषप्रयोजनेन विशेषणप्रयोगः यत्र भवति तत्र परिकरः। अलङ्कारः परिकरः साभिप्राये विशेषणे इति अलङ्कारस्य लक्षणम्। नाम कारिका
भाषायां साभिप्रायस्य अर्थः प्रसंगे उपकारः इत्यर्थः। परिकरोति प्रकृतार्थम् उपकरोति इति परिकरः इति। विशेष अभिप्रायेण विशेषणानां प्रयोगस्तु परिकरः भवति। उदाहरणं पश्यन्तु। सुधांसु कलितोत्थंसस्तापं हरतु वः शिवः। सुधांसु कलितोत्थंस इति विशेषणेन सुधांसोः शीतरश्मित्वात् तद्वति शिवे संतापशमकत्वस्य औचित्यं सूचितं भवति इति विशेषणस्य साभिप्रायत्वात् अत्र परिकरालङ्कारः इति। साभिप्राये विशेषणे नाम प्रसंगे विशेषणतया यत्र भवति अथवा विशेष प्रयोजनेन विशेषणस्य प्रयोगः यत्र क्रियते तत्र परिकरालङ्कारः। एवं आमाता। तदनन्तरं तुल्ययोगिता तुल्ययोगितालङ्कारः। अतिशयोक्त्यलङ्कारः इति कश्चन अलङ्कारः अस्ति। तत्र बहवः भेदाः सन्ति। अतिशयोक्ति नाम यदा वयं भाषणं कुर्मः तस्मिन् समये यदि अधिकम् उच्यते चेत् अतिशयोक्तिर्मास्तु इति कथयामः। अतिशयेन उक्तिः अतिशयोक्तिः नाम्ना एव अवगच्छति तस्य अलङ्कारस्य लक्षणम्। अतिशयेन उक्तिः अतिशयोक्तिः इति तस्य व्युत्पत्तिः अपि। अतिशयोक्त्यलङ्कारे षड् भेदाः सन्ति। भेदविषये मास्तु इदानीं प्रायः बहवः सन्ति इति हेतोः एकं पश्यामः। अत्यन्त अतिशयोक्तिः, अक्रमातिशयोक्तिः, अत्यन्त अतिशयोक्तिः, चपलातिशयोक्तिः, सम्बन्धातिशयोक्तिः एवं रूपेण षट् प्रकाराः अतिशयोक्तिप्रकाराः सन्ति। अतिशयोक्तिर्नाम केवलं अतिशयेन उक्तिः यत्र भवति तत्र अतिशयोक्तिः इति मनसि संस्थापयन्तु। तदनन्तरं तुल्ययोगिता यत्र अनेक प्रस्तुतानाम् अथवा अप्रस्तुतानां पदार्थानां एकक्रियया गुणेन वा अन्वयः वर्ण्यते तत्र तुल्ययोगितालङ्कारः भवति। ओके। अनेक प्रस्तुतानाम् अथवा अप्रस्तुतानां मुख्य अमुख्य इत्यर्थः। मुख्यपदार्थानाम् अथवा अमुख्यपदार्थानां प्रस्तुतानाम् अथवा अप्रस्तुतानां पदार्थानाम् एकक्रियया गुणेन वा अन्वयः यत्र वर्ण्यते तत्र तुल्ययोगितालङ्कारः। तस्य लक्षणं क्रियादिभिरनेकस्य तुल्यता तुल्ययोगिता इति। क्रियादिभिः अनेकस्य तुल्यता तुल्ययोगिता। तुल्यता नाम समानत्वम् इत्यर्थः। उदाहरणं संकुचन्ति सरोजानि स्वैरिणी वदनानि च। अत्र चन्द्रोदयवर्णन प्रसंगे कमलस्य संकोचः भवति। यथा
तथा व्यभिचारिणी स्त्रीणां मुखमालिन्यम् अनयोः द्वयोः प्रस्तुत पदार्थयोः संकोचरूपैकक्रियया अन्वयः वर्णितः। संकुचन्ति सरोजानि यदा चन्द्रोदय समये सरोजानि किं भवन्ति? विकसितानि भवन्ति वा? संकुचितः भवति, मुकुलीभूतानि भवन्ति। एवमेव स्वैरिणी वदनानि च। स्वैरिणी या स्वेच्छतया अभिसरति, अभिसारिका इति वा चिन्तयतु, तस्याः मुखमपि संकुचं भवति, मुखमालिन्यं भवति। व्यभिचारिणी स्त्रीणां मुखमालिन्यं भवति, नाम अनयोः द्वयोः वस्तु प्रस्तुतपदार्थयोः, एकं तावत् सरोजं, द्वितीयं मुखं। चन्द्रोदयसमये सरोजम् अपि संकुचितं भवति, एवमेव स्वैरिण्याः विषये अपि स्वैरिण्याः मुखमपि संकोचं भवति। नाम एकस्यैव संकुचन्ति इति एका एव क्रिया अस्ति। सा एव संकोचक्रिया सरोजे कल्पितुं शक्यते, एवं मुखे अपि कल्पितुं शक्यते। तस्मात् तुल्ययोगिता, समानत्वम्। प्रस्तुतानाम् अथवा अप्रस्तुतानां पदार्थानाम् एकक्रियया गुणेन वा अन्वयः क्रियते यत्र वर्ण्यते तत्र तुल्ययोगिता अलङ्कारः। इदानीं श्रूयते वा? श्रूयते, सम्यक् श्रूयते। कश्चन मेसेज् प्रेषितवान्, तस्मात् अस्तु। तुल्ययोगिता अलङ्कारस्य उदाहरणं, तुल्ययोगितायाः उदाहरणं किं? संकुचन्ति सरोजानि स्वैरिणी वदनानि च। सरोजानि स्वैरिणी वदनानि। अत्र प्रस्तुतम् अप्रस्तुतं, मुख्यम् अमुख्यम्, अत्र साधारणम्, एवं क्रिया तावत् एका एव क्रिया, संकोचक्रिया। यत्र भवति तत्र तुल्ययोगिता। अवगतः वा? अनन्तरं दीपकम्। यत्र प्रस्तुत अप्रस्तुतयोः उभयोः अपि प्रस्तुतस्य अथवा केवलं न अप्रस्तुतस्य उभयोः अपि एकगुणक्रियाभिः सह सम्बन्धे चेत् तत्र दीपकालङ्कारः भवति। एकस्यैव धर्मस्य समस्ते वाक्ये दीपवद अन्वयात्। दीपकमिति नाम अलङ्कारः। एकस्यैव धर्मस्य समस्ते वाक्ये दीपवत् यत्र अन्वयः भवति, नाम मध्ये कर्तनं न भवति। प्रस्तुतानां च तुल्यत्वे दीपकं मतम्। तुल्यत्वं, समानत्वं भवति अत्र। कुत्र? प्रस्तुताप्रस्तुतयोः तुल्यत्वे दीपकमिति दीपकस्य लक्षणम्।
मेधां बुधः सुधाम् इन्दुर्बिभ्रति वसुधां भवान्। बुधः इन्दुश्च उभावपि अप्रस्तुतौ एव। राजा प्रस्तुतः। विभर्ति इति धारणरूपा क्रिया प्रस्तुताप्रस्तुतयोर्मध्ये स्थिता सति उभयमर्थं दीपयति। What's this one? मेधां बुधः सुधाम् इन्दुः बिभर्ति वसुधां भवान्। वसुधां भूमिं भाययति। कः भाययति? राजा प्रस्तुतः। अत्र वर्णनीयत्वात् राजा तावत् प्रस्तुतः अस्ति। बुधः इन्द्रश्च उभावपि अप्रस्तुतौ। अत्र प्रस्तुताप्रस्तुतयोर्मध्ये एकगुणात् क्रियाभिः सा गुणा विभर्ति धारणरूपा क्रिया। सा क्रिया अस्ति इति हेतोः अत्र उभयमर्थं दीपयति। तदेव दीपकालङ्कारः। प्रस्तुत अप्रस्तुतयोः उभयोः अपि एकगुणात् क्रियाभिः सह सम्बन्धः यत्र वर्ण्यते तत्र दीपकालङ्कारः। अस्य उदाहरणमस्ति मेधां बुधः सुधाम् इन्दुः बिभर्ति वसुधां भवान्। भवान् नाम राजा इत्यर्थः। वस्तुतः भवान् वसुधां बिभर्ति इति वक्तव्यः। राजा भाययति इति वक्तुं शक्यते। किमर्थं पुनः अत्र बुधः इन्दुश्च उभावपि अप्रस्तुतौ एव। यत्र एकगुणक्रियाभिः दीपवत् वर्णितः अन्वयः कृतः तत्र दीपकालङ्कारः। स्पष्टं वा दीपकालङ्कारम्? तदनन्तरं व्यतिरेकः। व्यतिरेकः इति कश्चन अलङ्कारः। अत्र उपमानापेक्षया उपमेयस्य आधिक्यम् अथवा न्यूनत्वं वर्ण्यते तत्र व्यतिरेकालङ्कारः। उपमानापेक्षया उपमेयस्य आधिक्यं भवेत् उपमालङ्कारे। परं व्यतिरेके पश्यन्तु उपमानापेक्षया उपमेयस्य आधिक्यम् अथवा न्यूनत्वं वा यत्र वर्ण्यते तत्र व्यतिरेकालङ्कारः। अर्थात् उपमान उपमेययोः विशेषः वैलक्षण्यं वर्ण्यते चेत् व्यतिरेकालङ्कारः। व्यतिरेको विशेषश्चेत् उपमान उपमेययोः इति उपमानस्य लक्षणं। व्यतिरेकस्य लक्षणं क्षम्यताम्। व्यतिरेकः विशेषश्चेत् उपमान उपमेययोः। उदाहरणं पश्येत्। युगोन्नताः सन्तः किन्तु प्रकृतिकोमलाः। शैला इव उन्नताः सन्तः नाम सत्पुरुषाः कथं भवन्ति? शैलाः
इव शैल नाम पर्वतम् इत्यर्थः सत्पुरुषाः पर्वतवत् भवन्ति उन्नताः भवन्ति किन्तु प्रकृतिकोमलाः परं पर्वतं कथं भवति काठिन्यं भवति सत्पुरुषाः कथं भवन्ति कोमलत्वेन व्यवहरन्ति उदाहरणे शैला युवोन्नताः सन्तः किन्तु प्रकृतिकोमलाः इत्यस्मिन् उदाहरणे उपमानभूताः पर्वताः प्रकृत्या कठिनरूपाणां भवन्ति उपमेयभूताः सज्जनास्तावत् कथं भवन्ति कोमलत्वेन व्यवहरन्ति अत्र उपमानभूतपर्वतानाम् अपेक्षया उपमेयभूतानां प्रकृतिकोमलत्वं सज्जनानाम् आधिक्यं वर्णितम् अतः अत्र व्यतिरेकालङ्कारः उपमानभूताः पर्वताः प्रकृत्या कठिनरूपाणाम् उपमेयभूताः सज्जनाः उपमानभूतपर्वतानाम् अपेक्षया उपमेयभूतानां सज्जनानां कोमलत्वम् आधिक्यं वर्णितम् अनेन कारणेन अत्र व्यतिरेकालङ्कारः स्पष्टं वा स्पष्टम् अस्तु तदनन्तरं समासोक्तिः समासेन नाम संक्षेपेण उक्तिः समासोक्तिः इति प्रस्तुतवृत्तान्तेन यदि अप्रस्तुतवृत्तान्तस्य प्रतीतिः भवति चेत् तत्र समासोक्तिरलङ्कारः नाम प्राकरणिकेन अप्राकरणिकस्य प्रतीतिः भवति चेत् वर्णनीये प्रकृते अप्रकृतस्य प्रतीतिरेव समासोक्तिः समासोक्तिः परिस्फूर्तिः प्रस्तुते अप्रस्तुतस्य चेत् इति समासोक्तेः लक्षणम् प्रस्तुतवृत्तान्तेन अप्रस्तुतवृत्तान्तस्य प्रतीतिः भवति चेत् तत्र समासोक्तिः तस्य उदाहरणम् अयम् ऐन्द्रियमुखं पश्य रक्तश्चुम्बति चन्द्रमाः उदाहरणस्य भावम् इत्थमस्ति किम् पश्य अयं रक्तः चन्द्रमाः ऐन्द्रियमुखं चुम्बति अर्थात् पूर्वदिशि चन्द्रमाः उदेति इति तात्पर्यम् अत्र चन्द्रोदयवर्णनं प्रस्तुतं प्राकरणिकम् नायिका नायकरूपार्थः अप्रस्तुतः अत्र चन्द्रोदयवर्णनेन प्रस्तुतेन नायिका नायकरूप अप्रस्तुतार्थस्य प्रतीतिः भवति अर्थात् नायकः अनुरक्तेन नायिकायाः मुखं चुम्बति अयम् ऐन्द्रियमुखं पश्य रक्तश्चुम्बति चन्द्रमाः इति समासोक्तिरलङ्कारः दृष्ट्वा
चन्द्रीमुखं पश्य रक्तश्चुम्बति चन्द्रमाः इत्युक्ते सति पूर्वदिशि चन्द्रमाः उदेति इति तात्पर्यम्। यदा चन्द्रः उदेति तदानीं रक्तवर्णे भवति। अत्र चन्द्रोदयवर्णनं प्रस्तुतम्, परं नायिका नायकरूपार्थः अप्रस्तुतः। चन्द्रोदयवर्णनरूपेण चन्द्रोदयरूपवर्णनेन वा अप्रस्तुत, अर्थात् नायकः अनुरक्तेन नायिकायाः मुखं चुम्बति इति समासोक्तिरलङ्कारः। स्पष्टं वा? तदनन्तरं पर्यायोक्ति अलङ्कारः। प्रकारान्तरेण उक्तिः पर्यायोक्तिः। नाम वर्णनीयं वस्तु साक्षात् शब्देन अनुक्त्वा प्रकारान्तरेण यदि कथ्यते चेत् पर्यायोक्ति अलङ्कारः भवति। तेलुगु भाषायाम् एवं वदन्ति डोङ्क तिरुगुडु इति। साक्षात् वक्तुं शक्यते, नाम अथवा साक्षात् प्रष्टुं शक्यते, माता धनम् अपेक्षते इति। तदपेक्षया सर्वे तत्र खादन्ति, सर्वे शाटिकां स्वीकुर्वन्ति, सर्वे तत्र भ्रमन्ति, एवम् उक्ते सति तत्र अर्थः कः? धनम् अपेक्षते इति अर्थः। साक्षात् न वदति पुत्री धनम् अपेक्षते इति। यत्र तथा भवति तदानीं पर्यायोक्तिः। प्रकारान्तरेण उक्तिः पर्यायोक्तिः। वर्णनीयं वस्तु साक्षात् शब्देन अनुक्त्वा प्रकारान्तरेण यदि कथ्यते चेत् तत्र पर्यायोक्तिरलङ्कारः। प्रस्तुतैः वर्णितैः कार्यकारणादिभिः प्रतिपादिते सति पर्यायोक्त्यलङ्कारः। तस्य लक्षणं किम्? कार्याद्यैः प्रस्तुतैरुक्तेः पर्यायोक्तिं प्रचक्षते। उदाहरणं तृणान्यङ्कुरयामास विपक्ष नृपसद्मसु। तृणानि अंकुरयामास। हे राजन्, भवता शत्रवः व्यापादितः इति प्रतिपाद्यं विपक्ष नृपसद्मसु तृणाङ्कुरेण प्रतिपादितम् इति वक्तव्यस्य प्रकारान्तरेण अमङ्गलरूप अश्लीलदोषस्य परिहारः एव पर्यायोक्त्यलङ्काररूपेण परिणमति इति पर्यायोक्त्य अलङ्कारस्य उदाहरणमिदम्। तृणानि अंकुरयामास विपक्ष नृपसद्मसु, नाम शत्रुसद्मसु तृणानि अंकुरयामास। हे राजन्, भवता शत्रवः व्यापादितः इति प्रतिपाद्यं विपक्ष नृपसद्मसु कर्तव्यस्य प्रकारान्तरेण अमङ्गल अश्लीलपद दोषस्य परिहारः एव पर्यायोक्त्य अलङ्कारः। प्रकारान्तरेण उक्तिः यत्र विहितः
यत्र कृतः तत्र पर्यायोक्ति अलङ्कारः। ओके, आमता तदनन्तरं स्वभावोक्ति अलङ्कारः। केचन वदन्ति सः अलङ्कारः एव नास्ति इति। नाम स्वभावं यदि वदन्ति चेत् सः अलङ्कारः न भवति, तस्य स्वभावः एव उक्तः इति। केचन अलङ्कारत्वेन स्वभावोक्त्यलङ्कारं नाङ्गीकुर्वन्ति। तथापि जयदेवमते स्वभावोक्त्यलङ्कारः इति कश्चन अलङ्कारः अस्ति। तथैव वक्रोक्तिः। वक्रा नाम वक्रा उक्तिः एव वक्रोक्तिः। किमपि वाक्यं साक्षात् नोक्त्वा भङ्गीभनित्या अन्यथा रूपेण उच्यते चेत् वक्रोक्तिरलङ्कारः भवति। स च पुनः श्लेषवक्रोक्ति, काकुवक्रोक्ति इति वक्रोक्ति द्विधा भवति। तदनन्तरं प्रश्नोत्तर अलङ्कारः। एकस्मिन् एव श्लोके प्रश्नः भवति, तदनु उत्तरमपि भवति। प्रश्नोत्तरं क्रमेणोक्तौ स्यूतमुत्तरमुत्तमम्। प्रश्नः भवति, उत्तरमपि भवति क्रमेण। झटिति तस्य समाधानमपि भवति चेत् प्रश्नोत्तरालङ्कारः। यत्र असौ वेतसी पान्थ तत्रासौ सुतरा सरितम्। हे पान्थ, यत्र असौ वेतसलता कुञ्जं तत्रासौ दृश्यमाना नदीमुखेन नदी सुखेन तरितुं शक्या। यत्र असौ वेतसी पान्थ तत्र असौ सुतरा सरित्। अस्य वाक्यस्य वाच्यमुखेन व्यङ्ग्यमुखेन वा उभयदा प्रतिपादितुं कर्तुं शक्यते। वाच्यमुखेन किं प्रतिपादयन्ति? कुत्र नदी तरितुं योग्या इति वाच्यमुखेन। तदानीं कस्यचित् पथिकः किं वदति? तस्य उत्तरं नायिका वेत्त सकुञ्जस्थाने नद्या तरणयोग्यत्वं संकेतयति। उत्तरवाक्येन प्रश्नस्य कल्पना अवश्यमेव कर्तव्या। उदाहरणार्थं, किं भवान् कुशलं वा इति यदि पृष्टे सति उत्तरम् आं कुशलमिति वक्तव्यम्। तदानीं कथं वदन्ति? कथं वा कुशलं भवामि इति उत्तरं भवति। तत्र पुनः प्रश्नः उदेति, केन कारणेन भवान् तथा कथयति इति। तदानीं तस्य कारणं वदति। एतादृशपुत्रः मम समीपे अस्ति, कथं वा अहं सुखेन तिष्ठामि इति। तत्र प्रश्नोत्तर क्रमः यत्र भवति तत्र प्रश्नोत्तरालङ्कारः इति। स्पष्टं वा? माता स्पष्टम्। एवं मुख्यतया कानिचन अलङ्कारान् स्वीकृत्य मया प्रतिपादितम्। अत्र वस्तुतः शताधिकाः सन्ति। प्रायः अहं 20 अलङ्कारान् वा इतोपि 25 वा तथा उक्तवती। उक्ते अलङ्कारे कोऽपि संशयः अस्ति चेत् पृच्छन्तु। अथवा अखिला माता स्थगयामो वा कक्ष्या? आमता संशयः अस्ति वा कस्यापि?
अमुदमाता वदतु। नमस्कारः माता। मम मम द्वे प्रश्ने स्तः। प्रथमः एकस्मिन् श्लोके यथा वयं वर्णानां घनविभजनं कुर्मः चेत् कः छन्दसः इति ज्ञातुं शक्यते एव, परन्तु अलङ्कारविषये कथं जानीमः? तदेव तस्य लक्षणं भवति खलु। लक्षणम् आधारीकृत्य भवती किं वदति इदानीं छन्दसि विषये उच्यते। छन्दः नाम अक्षरान् गणनां कृत्वा तत्र कः छन्दः इति वक्तुं शक्यते इति खलु। आम् आम्। परम् अत्र कथम् इत्युक्ते एकैकस्य अलङ्कारस्य एकैकं लक्षणं प्रतिपादितम्। तं लक्षणम् आधारीकृत्य यत्र श्लोके पठामः, यत्र श्लोके दृश्यते तत्र सः अलङ्कारः इति मन्तव्यः। वस्तुतः अलङ्कारोऽयम् इति यस्मिन् कस्मिन् श्लोके स्पष्टतया न भवति। तम् उदाहरणं दृष्ट्वा तत्र कः अलङ्कारः, कः रसः, गुणः कः, गुणं किमस्ति इति वयं चिन्तनीयम्। इत्युक्ते ततः प्राक् तस्य लक्षणं किमिति अस्माकं मनसि भवेत्, कण्ठस्थीकरणीयः। अलङ्कारस्य लक्षणं किम् इति यथा कण्ठस्थीक्रियते चेदेव तस्य उदाहरणम् अथवा यत्किमपि श्लोकं पठित्वा तत्र अयम् अलङ्कारः इति वक्तुं प्रभवामः, अन्यथा सुतरां न शक्यते। अर्थमपि जानीमः, जानन्ति चेदेव कर्तुं शक्यते किल। श्लोकस्य अर्थः अपि अस्माभिः ज्ञातव्यम् एव किल। सत्यम्। अस्तु माता, अग्रिमः प्रश्नः पद्ये किं न जानीमः। पद्ये भवती इदानीम् उक्तवती, अनेकान् उदाहरणान् दत्तवती। गद्ये अपि अलङ्कारः भवेयुः स्यात्? गद्ये वा? आम् आम् भवत्येव। आम् भवति। अस्तु माता, स्वागतम्। अनन्तरं कस्यापि नास्ति संशयः? माता, एतावत् अलङ्काराणि वयं कथं स्मरामः? किञ्चित् कठिनम् अस्ति। न न न न कठिनं नास्ति। कठिनं नास्ति। यतोहि इदानीं भवत्याः अधीने पुस्तकं नास्ति। यदि पुस्तकं तत्रापि तस्य लक्षणं किमिति आदौ ज्ञेयम्। इदानीं रामशब्दः कथं जानीमः? रामशब्दं पठित्वा रटनं कृत्वा खलु। आम् आम्, अभ्यासं कृत्वा कृत्वा बुद्धौ संस्थापितः। तथैव प्रयासः करणीयः। न तु केवलम् अलङ्कारविषये, यस्य कस्यापि विषये वा प्रयासः अपेक्षते, अभ्यासः अपेक्षते। अनभ्यासे विषं विद्या भवति, विद्यापि विषं भवति। तस्मात् सर्वदा अभ्यासः करणीयः। कथं वा स्मर्यते अथवा चिन्तनीयम्। माता, तादृशः अलङ्कारः सर्वेषां भाषायाम् अस्ति वा माता? सन्ति वा? तेलुगु भाषायाम् अस्ति, तमिळु भाषायां न सन्ति वा? तमिळ् भाषायाम्
अपि अस्ति माता अस्ति माता बहूनि अस्ति प्रायः भवन्ति तेलुगु तमिळ् लिटरेचर् अहं जानामि तथा तस्मात् सर्वे वदन्ति खलु सर्वासु भाषासु भवत्येव कालमेघपुलवर् कालमेघपुलवर् तमिळ् पण्डितस्य नाम कालमेघपुलवः காலமேகப்புலவர் இலக்கண மொழிகள் மாதையா அணி இலக்கணம் किं किम् उच्यते Mata, he is referring to a poet who is known for his Slesha. So there he is punning with the words, which gives two meanings, the same shloka. That poet's name is Kalamegha. ओके ओके So he is not referring to this Alankara. He is talking about this Slesha. भवति श्लेषालङ्कारः अपि भवति So there he is punning with the words. The same poem will give two different meanings. सत्यं सत्यं तथा भवति किञ्चित् PDF अस्ति वा माता तदेव पृष्टवन्तः बालाजी महोदयः अपि प्रयत्नं कृत्वा प्रेषयिष्यामि अस्तु अस्तु अवश्यं किञ्चित् समयं दीयतां मह्यं श्वः परश्वः अपि अत्र कलाशालायां सन्ति प्रातः माता न श्रूयते माता Yesterday something was displayed. Whether you heard displayed, Mata? No. बालाजी महोदय बालाजी महोदयेन दत्तम् एकं PDF अस्ति हरि ओम् It was माता इदानीमेव श्रूयते माता किं माता इदानीमेव श्रूयते परीक्षा चलदस्ति विश्वविद्यालये परीक्षा श्वः परश्वः अपि परीक्षा अस्ति परीक्षा समाप्य तदनन्तरं प्रेषयिष्यामि PDF इति उच्यते मया अस्तु माता धन्यवादः. ओके धन्यवादः अस्तु तर्हि मिलामः अस्तु माता माता शान्तिमन्त्रं वदतु माता विजयकुमारी माता विजयलक्ष्मी माता वदतु अस्तु माता सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः धन्यवादः माता धन्यवादः